આપણે જોઈ રહ્યા હતા વર્તમાનમાંથી ભૂતકાળ અને સાથે સાથે ઘટાવતું પ્રત્યય અર્થ વર્તમાનમાંથી ઘટાવતું લગાવીએ તો બને છે ભૂતકાળનો અર્થ બને છે, સરળતા માટે કરવામાં આવ્યો છે. અભ્યાસ ચત્વારિંશત અધિકમ એકશતમ 140 તવતુ પ્રત્યયાંતે પરિવર્તનમ પુલ્લિંગ સ્ત્રીલિંગ પુલ્લિંગ સ્ત્રીલિંગ ઉદાહરણાનુગુણમ વાક્યાની લિખંતુ વદંતુ, ઉદાહરણ કે અનુસાર રૂપો કો લિખીએ બોલીએ. ઉદાહરણમ જનાહા નૃપમ અસ્તુવન જનાહા બહુવચન નૃપમ અસ્તુવન માણસો રાજાને રાજાની રાજાને દ્વિકર્મ છે એટલે સ્તુતિ કરતા હતા. જનાહા નૃપમ સ્તુતવંતઃ જનાહા નૃપમ સ્તુતવંતઃ. વૈદ્યઃ રુગ્ણમ અપૃચ્છત વૈદ્યઃ રુગ્ણમ. શું થશે પછી આગળ? પૃષ્ઠવાન સર. પૃષ્ઠવાન પુલ્લિંગ ફાયર. હા સર. જનાહા નૃપમ અસ્તુવન જનાહા નૃપમ સ્તુતવંતઃ વૈદ્યઃ રુગ્ણમ અપૃચ્છત વૈદ્યઃ રુગ્ણમ પૃષ્ટવાન અહમ શાલામ અગચ્છમ અહમ શાલામ ગતવાન. સર અહીંયા અહમ છે એટલે પુલ્લિંગમાં બોલીએ તો ચાલે ને? હવે જેટલા સર્વનામ છે ત્યાં પુલ્લિંગમાં બોલવાનું કે પછી? હા. સહ મામ અસ્મરત સહ મામ સ્મૃતવાન જનકઃ પુત્રમ અપીડયત જનકઃ પુત્રમ પીડિતવાન જનની પુત્રીમ અવદત જનની પુત્રીમ ઉદિતવતી મૃગાઃ વ્યાધમ અપશ્યન મૃગાઃ વ્યાધમ દૃષ્ટવંતઃ આવામ દેવમ અસ્મરાવ આવામ દેવમ સ્મૃતવંતૌ ત્વં બાલમ અનયઃ ત્વં બાલમ નીતવાન બાલૌ ક્રીડામ અક્રીડતામ બાલૌ ક્રીડામ ક્રીડિતવંતૌ યુવામ જનકમ અદર્શયતમ યુવામ જનકમ દૃષ્ટ યુવામ જનકમ દૃષ્ટવંતૌ સેવકાઃ ભારમ અનયન સેવકાઃ ભારમ નીતવંતઃ બાલૌ શ્લોકમ અવદતામ બાલૌ શ્લોકમ ઉદિતવંતૌ ભક્તાઃ દેવમ અસ્મરન ભક્તાઃ દેવમ સ્મૃતવંતઃ વયમ શૈલમ અપશ્યાવ વયમ શૈલમ દૃષ્ટવંતઃ યૂયમ પુરાણમ અપઠત યૂયમ પુરાણમ પઠિતવંતઃ એષઃ પુષ્પમ અસ્પૃશત એષઃ પુષ્પમ સ્પૃષ્ટવાન રાક્ષસાઃ આંજનેયમ અપશ્યન રાક્ષસાઃ આંજનેયમ દૃષ્ટવંતઃ ઇન્દ્રઃ રામમ અનમત ઇન્દ્રઃ રામમ નતવાન અહમ ઔષધમ અપિબમ અહમ ઔષધમ પીતવાન વ્યાધઃ મૃગમ અમારયત વ્યાધઃ મૃગમ. સર અહીંયા અમારયત નું શું થશે? મૃતવાન મારિતવાન મારિતવાન. હા. વ્યાધઃ મૃગમ મારિતવાન
जनाहा रामम अस्मरन, जनाहा रामम स्मृतवंत, सह देवम अनमत, सह देवम नतवान, महिला पुष्पम अधरत, महिला पुष्पम धरितवती, बालिका वृक्षम अपश्यत, बालिका वृक्षम दृष्टवती, गोपालः कृष्णम अस्मरत, गोपालः कृष्णम स्मृतवत स्मृतवन स्मृतव स्मृतवान, हाँ गोपालः कृष्णम स्मृतवान। 140 ने 20, 140 ने 20। एक सौ चालीस विश हाँ सर, मारी तो आनत छे। बराबर ने। हाँ पीना हाँ सर। जनाहा नृपम अस्तुवन, जनाहा नृपम स्तुतवंतः, वैद्यः रुग्णम अपृच्छत्, वैद्यः रुग्णम पृष्टवान्, अहम् शालाम् अगच्छम्, अहम् शालाम् गतवान्, सः माम् अस्मरत्, सः माम् स्मृतवान्, जनकः पुत्रम् अपीडयत्, जनकः पुत्रम् पीडितवान्, जननी पुत्रीम् अवदत्, जननी पुत्रीम् उदितवती, मृगाः व्याधम् अपश्यन्, मृगाः व्याधम् दृष्टवन्तः, आवाम देवम अस्मराव, आवाम देवम स्मृतवंतौ, त्वं बालम अनयः, त्वं बालम नीतवान्, बालौ क्रीडाम अक्रीडताम, बालौ क्रीडाम क्रीडितवंतौ, युवाम जनकम अदर्शयतम, युवाम जनकम दृष्टवंतौ, सेवकाः भारम अनयन, सेवकाः भारम नीतवन्तः, बालौ श्लोकम अवदताम, बालौ श्लोकम उदितवन्तौ, भक्ताः देवम अस्मरन्, भक्ताः देवम स्मृतवन्तः, वयम शैलम अपश्याम, वयम शैलम दृष्टवन्तः, यूयं पुराणम अपठत अपठत, यूयं पुराणम पठितवन्तः, एषः पुष्पम अस्पृशत् अस्पृशत्, एषः पुष्पम स्पृष्टवान्, राक्षसाः आञ्जनेयम् अपश्यन्, राक्षसाः आञ्जनेयम् दृष्टवन्तः, इन्द्रः रामम् अनमत्, इन्द्रः रामम् नतवान्, अहम् औषधम् अपिबम्, अहम् औषधम् पीतवान्, व्याधः मृगम् अमारयत्, व्याधः मृगम् मारितवान्, जनाः रामम् अस्मरन्, जनाः रामम् स्मृतवन्तः, सः देवम् अनमत्, सः देवम् नतवान्, महिला पुष्पम् अधरत्, महिला पुष्पम् धरितवत्यः, महिला महिले ना महिला पुष्पम धरितवती, बालिका वृक्षम अपश्यत्, बालिका वृक्षम दृष्टवती, गोपालः कृष्णम अस्मरत्, गोपालः कृष्णम स्मृतवान्। 23 ધ્રુતવતી છે કે ધારિતવતી છે? 23, 140 ધ્રુતવતી। અને સર 10માં દર્શિતવંતો, દૃષ્ટવંતો નહીં સર, અહીંયા છે દર્શિતવંતો। દર્શિતવંતો, દસમામાં જનકમ અદર્શય, હા દર્શાવવું છે, બરાબર બતાવવું નહીં પણ। હા નરેશ,
जनाहान रूपम अस्तुवन जनाहान रूपम स्तुतवंतः वैदः रुग्णम् अपृच्छत् वैदः रुग्णम् पृष्टवान्। हरी शब्द कयो छे नरेश एकमा हाँ वह शब्द वैद्य हाँ वैद्य रुग्णम पृष्टवान्। अहम शालाम अगच्छम अहम शालाम गतवान् सह माम अस्मरत् सह माम स्मृतवान्। जनकः पुत्रम् अपीडयत् जनकः पुत्रम् पीडवान् पीड़ितवान। पीडितवान्। जननी पुत्रीम् अवदत् जननी पुत्रीम् उदितवती। मृगाः व्याधम् अपश्यन् मृगाः व्याधम् पृष्टवन्तः दृष्टवन्तः। आवां देवम् अस्मराव आवां देवं स्मृतवन्तौ। त्वं बालम् अनयः त्वं बालं नीतवान्। बालौ क्रीडाम् अक्रीडताम् बालौ क्रीडाम् क्रीडितवन्तौ। युवां जनकम् अदर्शयतम् युवां जनकं दृष्टवन्तौ। सेवकाः भारम् अनयन् सेवकाः भारम् नीतवन्तः। बालौ श्लोकम् अवदताम् बालौ श्लोकम् वदतु साहेब उदवन्तौ उदितवन्तौ उक्तवन्तौ। भक्ताः देवम् अस्मरन् भक्ताः देवं स्मृतवन्तः। वयं शैलम् अपश्याम वयं शैलं दृष्टवन्तः। यूयं पुराणम् अपठत यूयं पुराणं पठितवन्तः। एषः पुष्पम् अस्पृशत् एषः पुष्पं स्पृशवती पृष्टवान। स्पृष्टवान्। राक्षसः आञ्जनेयम् अपश्यन् राक्षसः आञ्जनेयं दृष्टवन्तः। इन्द्रः रामम् अनमत् इन्द्रः रामं नीतवान्। अहम् औषधम् अपिबम् अहम् औषधं पीतवान्। व्याघः मृगम् अमारयत् व्याघः मृगं मारितवान्। जनाः रामम् अस्मरन् जनाः रामं स्मृतवन्तः। सः देवम् अनमत् सः देवं नीतवान्। महिला पुष्पम् अधरत् महिला पुष्पं धृतवती। बालिका वृक्षम् अपश्यत् बालिका वृक्षं दृष्टवान। दृष्टवती। हाँ दृष्टवती। गोपालः कृष्णम् अस्मरत् गोपालः कृष्णं स्मृतवान्। एकवारं प्रत्युत्तरम् उत्तरं पश्यामः। पृष्टवान् गतवान् स्मृतवान् पीडितवान् उदितवती दृष्टवन्तः षट् मृगाः व्याधम्।
अपश्यन् दृष्टवन्तः स्मृतवन्तौ नीतवान् क्रीडितवन्तौ दर्शितवन्तौ दर्शितवन्तौ दशम युवां द्विवचने दर्शितवन्तौ नीतवन्तः उदितवन्तौ स्मृतवन्तः दृष्टवन्तः पठितवन्तः स्पृष्टवान् दृष्टवन्तः नतवान् नतवान् पीतवान् मारितवान् स्मृतवन्तः नतवान् धृतवती दृष्टवती स्मृतवान् पलक जनाः नृपम् अस्तुवन् जनाः नृपम् स्तुतवन्तः वैद्यः रुग्णम् अपृच्छत् वैद्यः रुग्णम् पृष्टवान् अहं शालाम् अगच्छम् अहं शालाम् गतवान् सः मामम् अस्मरत् सः माम् स्मृतवान् जनकः पुत्रम् अपीडयत् जनकः पुत्रं पीडितवान् जननी पुत्रीम् अवदत् जननी पुत्रीम् उदितवती मृगाः व्याधम् अपश्यन् मृगाः व्याधं दृष्टवन्तः आवां देवम् अस्मरः आवां देवम् स्मृतवन्तौ त्वं बालम् अनयः त्वं बालौ नीतवन्तः बालौ क्रीडाम् अक्रीडताम् बालौ क्रीडाम् अक्रीडन्तौ युवां जनकम् अदर्शयतम् युवां जनकं दर्शितवन्तौ सेवकाः भारम् अनयन् सेवकाः भारम् नीतवन्तः बालौ श्लोकम् अवदताम् बालौ श्लोकम् उदितवन्तौ भक्ताः देवम् अस्मरन् भक्ताः देवम् स्मृतवन्तः वयं शैलम् अपश्याम वयं शैलम् दृष्टवन्तः यूयं पुराणम् अपठत् यूयं पुराणं पठितवन्तः यूयं बहुवचन हा पठितवन्तः यूयं पुराणं पठितवन्तः एषः पुष्पम् अस्पृशत् एषः पुष्पम् अस्पृष्टवान् राक्षसाः आञ्जनेयम् अपश्यन् राक्षसाः आञ्जनेयं दृष्टवन्तः इन्द्रः रामम् अनमत् इन्द्रः रामं नीतवान् नानत्वान् अहम् औषधम् अपिबम् अहम् औषधं पीतवान् व्याधः मृगम् अमारयत् व्याधः मृगं मारितवान् जनाः रामम् अस्मरन् जनाः रामम् स्मृतवान् सः देवम् अनमत् सः देवम् नीतवान् महिला पुष्पम् अधरत् महिला पुष्पं धृतवती बालिका वृक्षम् अपश्यत् बालिका वृक्षं दृष्टवती गोपालः कृष्णम् अस्मरत् गोपालः कृष्णं स्मृतवान् जिगीषा जी गुरुजी जनाः नृपम् अस्तुवन् जनाः नृपम् स्तुतवन्तः वैद्यः रुग्णम् अपृच्छत् वैद्यः रुग्णं पृष्टवान् अहं शालां गतवान् सः माम अस्मरत्
सह माम स्मृतवान् जनकः पुत्रम् अपीडयत् जनकः पुत्रम् पीडितवान् जननी पुत्रीम् अवदत् जननी पुत्रीम् उदितवती मृगाः व्यथम् अपच्छन् मृगाः व्यथम् दृष्टवन्तः आवां देवम् अस्मारौ अस्मार अस्मराव सरसु ये लखिलो बराबर छे अस्मराव अस्मराव हाँ मृगाः व्याधम् स्मृतवन्तः नहीं स्मृतवन्तौ देवम् क्या क्या जतु रही हम आम देवम अस्मराव देवम् सुसर स्मृतवन्तौ तो बोली त्वं बालम् अनयः त्वं बालम् नीतवान् बालौ क्रीडाम् अक्रीडताम् बालौ क्रीडाम् क्रीडितवन्तौ युवां जनकम् अदर्शयतम् युवां जनकम् दर्शितवन्तौ सेवकाः भारम् अनयन् सेवकाः भारम् नीतवन्तः बालौ श्लोकम् अवदताम् बालौ श्लोकम् उदितवन्तौ भक्ताः देवम् अस्मरन् भक्ताः देवम् स्मृतवन्तः वयं शैलम् दृष्टवन्तः यूयं पुराणम् अपठत् यूयं पुराणं पठितवन्तः एषः पुष्पम् अस्पृशत् एषः पुष्पं स्पृष्टवान् राक्षसः आञ्जनेयम् अपश्यन् राक्षसः आञ्जनेयम् दृष्टवन्तः इन्द्रः रामम् अनमद् इन्द्रः रामं नतवान् अहम् औषधं पीतवान् पीतवान् व्याधः मृगम् अमारयत् व्याधः मृगं मारितवान् जनाः रामम् अस्मरन् जनाः रामं स्मृतवन्तः सः देवं नीतवान् महिला पुष्पम् अधरत् महिला पुष्पम् अधरत् महिला पुष्पं धृतवती सर्म बोल बालिका वृक्षम् अपश्यत् अपच्छत् बालिका वृक्षं दृष्टवती गोपालः कृष्णम् अस्मरत् गोपालः कृष्णं स्मृतवान् अग्रे गच्छामः एकचत्वारिंशत् अधिकम् एकशतम् अभ्यासः तव तु प्रत्यान्ते परिवर्तनं पुल्लिङ्गे स्त्रीलिङ्गे वर्तमानकालरूपाणां साहाय्येन उदाहरणानुगुणं तव तु प्रत्यान्तपदानि योजयित्वा वाक्यानि रचयन्तु वर्तमान कालिक रूपों की सहायता से उदाहरण के अनुसार तव तु प्रत्यान्त पदों को जोड़कर वाक्य बनाइए।
रामः विद्यालयं गतवान्, जननी पुत्रं ताड़ितवती। जोड़ाई री तो मन नहीं पूछानो, हाँ तो बोल, तो पूछो नहीं तो पछी के रीते बोलानो। छोया वगैरह कह रही थे हूँ, क्या मैं अंदर जोड़ाई लो नहीं देखा तुम्हारो बस हारू बोल तो। जा तुम नहीं बोलू पर अगर जोड़ाई लो है नाम नहीं दिखाते हम पूछो। जनाह अनुपम अस्तुत्वन अस्तुवन जनाह अनुपम स्तुतवंत वैद्य रुग्णम अपृच्छत वैद्य रुग्णम पृष्टवान अहम शालाम अगच्छम अहम शालाम गतवान अहम अरे सह माम अस्मरत सह माम स्मृतवान जनक पुत्रम अपीड़यत जनक पुत्रम पीड़ितवान जननी पुत्रीम अवदत् जननी पुत्रीम उदितवती मृगः व्याघ्रं व्याधम् अपश्यन् मृगः व्याधम् दृष्टवन्तः आवां देवम् अस्मराव आवां देवम् स्मृतवान् स्मृतवन्तौ त्वं बालम् आनयः अनयः त्वं बालम् नीतवान् बालौ क्रीडाम् अक्रीडिताम् बालौ क्रीडाम् क्रीडितवन्तौ युवां जनकम् अदर्शयताम् युवां जनकम् दृष्टवन्तौ सेवकाः भारम् अनयन् सेवकाः भारम् नीतवन्तः बालौ श्लोकम् अवदताम् बालौ श्लोकम् उदितवन्तौ भक्तः देवम् अस्मरन् भक्तः देवम् स्मरितवन्तः वयं शैलम् अपश्यम् वयं शैलम् दृष्टवन्तः यूयं पुराणम् अपठत् यूयं पुराणं पठितवन्तः एषः पुष्पम् अस्पृशत् एषः पुष्पं स्पृष्टवान् राक्षसाः आञ्जनेयम् अपश्यम् राक्षसाः आञ्जनेयं दृष्टवन्तः इन्द्रः रामम् अनमत् इन्द्रः रामं नत्वान् अहम् औषधम् अपिबम् अहम् औषधं पीतवान् व्याधः मृगम् अमारयत् व्याधः मृगम् मारयताम् जनाः रामम् अस्मरन् जनाः रामम् स्मृतवन्तः सः देवम् अनमत् सः देवम् नत्वान् महिला पुष्पम् अधरत् महिला पुष्पम् धृतवती बालिका वृक्षम् अपश्यत् बालिका वृक्षम् दृष्टवती गोपालः कृष्णम् अस्मरत् गोपालः कृष्णम् धृतवान् चालू रखो अगर अगर चालू रखो। रामः थोड़ी नीचे कर रामः विद्यालयं गतवान् जननी पुत्रम् रामः विद्यालयं गतवान् जननी पुत्रम् नीतवान् जनम आगळ जो कौसमा शू छे ओ एक मिनिट हा जननी पुत्रम् ताडितवती जनाः रूपम् उदितवान् अहम् क्रीडा जनाः छे बहुवचन छे क्रीडितवन्तः अरे जनाः रूपम् उदितवन्तः अहम् क्रीडामि
वयम जनकम अहम क्रीडाम अहम क्रीडाम क्रीडामि तो क्रीडा में भूतकाल करवानो छे। अहम क्रीडाम अक्रीडत लंग लकारे ने करवानो तावतु करवानो छे है तावतु लंग लकार नहीं करो तावतु गतवान वदित अब कई रीते रामः विद्यालयं गतवान जननी पुत्रं ताडितवती जनाः नृपं वदितवत उक्तवत नहीं मन नहीं फातु रे जता એટલે પહેલા લઈ લીધા આવે હા યાર તો પણ એવું હું હોઉં તો પૂછતા નહીં તો પછી મારે જોડાઈ રહેવાનો મતલબ નહીં ને બોલો બોલો આગળ હા યાર હા સર રામહ વિદ્યાલયમ ગતવાન જનની પુત્રમ તાડિતવતી જનાહ નૃપમ ઉદિતવંતઃ અહમ ક્રીડામ ક્રીડિતવાન વયમ જનકમ દૃષ્ટવંતઃ ત્વમ બાલમ સ્પૃષ્ટવાન રાવણઃ અનુજમ ત્યક્તવાન રાક્ષસાઃ દેવાન પીડિતવંતઃ ગોપાલઃ વૃષભમ પાલિતવાન બાલઃ પુષ્પમ સ્પૃષ્ટવાન પુત્રી જનનીમ સ્મૃતવતી યુયમ પરીક્ષામ દત્તવત્યઃ વનિતાઃ આભરણાનિ ધૃતવતી ધૃતવત્યઃ માર્જારઃ મૂષકમ ખાદિતવાન સિંહઃ ગજમ મારિતવાન વ્યાધઃ મૃગમ નીતવાન અહમ પુષ્પમ ઘ્રાતવતી ધૃતવતી પાચકઃ પાયસમ ના ઘ્રાતવતી સર ઘ્રાતવતી છે સર તો એ જોઈ લો એકવાર 16માં પછી બોલી દો પછી જોઉં છે કે 41 હા ખાતવતી હા છોડ અહમ પુષ્પમ ઘ્રાતવતી પાચકઃ પાયસમ પીતવાન દત્ત દેવઃ વરમ દત્તવાન દેવી અસુરમ હંસઃ સરોવરમ ગતવાન નૃપઃ પૃષ્ટવાન રામઃ સીતાવાન વિશ્વામિત્રઃ મારીચઃ દિત્વાન સેવકમ ત્યક્તવાન સર આ મારજા રહો એટલે શું થાય બિલાડો બિલાડી થાય હા મારજા રહ બિલાડો કેમ બિલાડી મારજારી એટલે બિલાડી પણ મારજા રહ એટલે હા સર બિલાડો મૂષક મુંદર પીના હા સર રામહ વિદ્યાલયમ ગતવાન જનની પુત્રમ તાડિતવતી જનાહ નૃપમ ઉદિતવંતઃ અહમ ક્રીડામ ક્રીડિતવાન વયમ જનકમ દૃષ્ટવંતઃ ત્વમ બાલમ સ્પૃષ્ટવાન રાવણઃ અનુજમ ત્યક્તવાન રાક્ષસાઃ દેવાન પીડિતવંતઃ ગોપાલઃ વૃષભમ પાલિતવાન બાલઃ પુષ્પમ સ્પૃષ્ટવાન પુત્રી જનનીમ સ્મૃતવતી યુયમ પરીક્ષામ દત્તવત્યઃ વનિતાઃ આભરણાનિ ધૃતવત્યઃ માર્જારઃ મૂષકમ ખાદિતવાન સિંહઃ ગજમ મારિતવાન વ્યાધઃ મૃગમ નીતવાન અહમ પુષ્પમ ઘ્રાતવતી પાચકઃ પાયસમ પીતવાન દેવઃ વરમ દત્તવાન દેવી અસુરમ મારિતવતી
हंसः सरोवरं गतवान्, नृपः सचिवं पृष्टवान्, रामः सीतां दृष्टवान्, विश्वामित्रः रामं नीतवान्, मारीचः रावणं उदितवान्, सेवकः भारं त्यक्तवान्। नरेश रामः विद्यालयं गतवान्, जननी पुत्रं ताडितवती, जनाः नृपम् उक्तवन्तः उदितवन्तः सर अहं क्रीडां क्रीडितवान्, वयं जनकः दृष्टवन्तः, त्वं बालं स्पृष्टवान्, रावणः अनुजं त्यक्तवान्, राक्षसः देवान् पीडितवन्तः, गोपालः वृषभं पालितवान्, बालः पुष्पं स्पृष्टवान्, पुत्री जननीं स्मृतवती, यूयं परीक्षां यच्छनु दत्तवती दत्तवत्यः वनितः आभरणानि धृतवत्यः मार्जारः मूषकं खादितवान्, सिंहः गजं मारितवान्, व्याधः मृगं नीतवान्, अहं पुष्पं घ्रातवती, पाचकः पायसं पीतवान्, देवः वरं दत्तवान्, देवी असुरं मारितवती, हंसः सरोवरं गतवान्, नृपः सचिवं स्पृष्टवान्, रामः सीतां दृष्टवती। रामः सीतां राम जुए छे पुल्लिंग। हाँ पुल्लिंग। रामः सीतां दृष्टवान्, विश्वामित्रः रामं नीतवान्, मारीचः रावणं उदितवान्, सेवकः भारं त्यक्तवान्। पलक रामः विद्यालयं गतवान्, जननी पुत्रं ताडितवती, जनाः नृपम् उदितवन्तः, अहं क्रीडां क्रीडितवान्, वयं जनकं न पृष्टवन्तः, त्वं बालं स्पृष्टवन्तः, रावणः बालं एकवचने त्वं बालं स्पृष्टवान्, स्पृष्टवान्, रावणः अनुजं त्यक्तवान्, राक्षसः देवान् पीडितवन्तः, गोपालः वृषभं पालितवान्, बालः पुष्पं स्पृष्टवन्तः, पुत्री जननीं स्मृतवती, यूयं परीक्षां दत्तवती दत्तवत्यः, वनिताः आभरणानि धृतवत्यः, मार्जारः मूषकं खादितवान्, सिंहः गजं मारितवान्, व्याधः मृगं नीतवान्, अहं पुष्पं घ्रातवती ने सर पाचकः पायसं पीतवान्, देव
वरम दत्तवान देवी असुरम मारितवती हंसः सरोवरम गतवान रूपः सचिवम पृष्टवान रामः सीताम स्पृष्टवान विश्वामित्रः रामं नीतवान मारीचः रावणं उदितवान सेवकः भारं त्यक्तवान। जी गुरु जी, बोलू भैया मीठो सर। हाँ, राम विद्यालय गतवान जननी पुत्रम ताड़ितवती जनाः नृपम उदितवन्तः अहम क्रीडाम क्रीडितवान वयम जनकम दृष्टवन्तः त्वं बालं पुष्टवान रावणः अनुजं त्यक्तवान राक्षसः देवान पीडितवन्तः गोपालः वृषभं पालितवान बालः पुष्पं स्पुष्टवान पुत्री जननीं स्मृतवान नहीं स्मृतवती यूयं स्त्री परीक्षां सराम दत्तवत्यः सुसर दत्तवत्यः दत्तवत्यः हाँ दत्तवत्या से जी दत्तवत्य पची वनिताः आभरणानि धृतवन्त्यः धृतवत्यः मार्जारः मृषकं खादितवान् सिंहः गजं मारितवान् व्याधः मृगं नीतवान् अहं महिला पुष्पं घ्रातवती पाचकः पायसं पायसं पीतवान् देवः वरं दत्तवान् देवी असुरं मारितवती देवी असुरं मारितवती हंसः हंसितवान् नृपः सचिवं पृष्टवान बोली सर हाँ नृप सचिव पृष्टवान सर बरोबर रामः सीताम रामः सीताम दृष्टवान विश्वामित्रः रामवान मार्यः रावणम उदितवान सर सेवकः भारं त्यक्तवान अग्रे गच्छामः अभ्यासः द्विचत्वारिंशत् अधिकम् एकशतं तवतु प्रत्यन्ते परिवर्तनम् एतां कथां पठन्तु वंचासे
દેખાય છે પાયલ? હા સર દેખાય છે, પણ થોડું આટલું બધું ક્રિયાપદ નાના વંચાય સાહેબ, ખૂન નહીં વંચાય સર. ક્રિયાપદ વંચાય છે. ચાલો આમ બરાબર. સર ઉપર વાળું જ રાખો, નીચે વાળા આમ તો અહીંયા તો. હા બસ આટલું રાખો સર. एताम कथाम पठन्तु, इस कहानी को पढ़िए. कश्चन व्याधः अस्ति, बन्ने रीते करवा जाइए, यानी लंग लकारे अने क्तवतु प्रत्ययान्ते. कश्चन व्याधः आसीत, कश्चन व्याधः, पछी शू थशे? अहीं बदलाशे नहीं, एनु ए छे. सह अतीव दुष्टः निष्करुणः च, एमां कोई छे नहीं क्रियापद. एकदा सह वनं गच्छति, एकदा सह वनं गतवान. अच्छा खाली जगह छे. पायल सर. गच्छति, क्वेश्चन हाँ बराबर. गच्छति नु अगच्छत अने गतवान, એટલે બંને બોલવાનું સર. હા, એટલે ત્રણ એક સાથે થઈ જાય. વર્તમાને લંગ લકારે તવતુ પ્રત્યાંતે. એટલે સર આજ એક વાક્ય બોલીએ તો એમાં પછી માત્ર ક્રિયાપદ ત્રણ જુદા જુદા બોલવાનું કે આખું વાક્ય ત્રણ વાર બોલવાનું? ચાલશે, ક્રિયાપદ એકલું. હા. કશ્ચન વ્યાધઃ આસીત, સહ અતીવ દુષ્ટઃ નિષ્કરુણશ્ચ, એકદા સહ વનમ અગચ્છત ગતવાન, તત્ર જાલમ પ્રસારયત. સર આ રીતે તો કઈ રીતે ફાવે, ડાયરેક્ટ બોલું? અપ્રસારયત અને પ્રસારિતવાન. હા, તત્ર જાલમ અપ્રસારયત પ્રસારિતવાન, એકા કપોતી જાલે અપતત, એકા કપોતી જાલે પતિતવતી, વ્યાધઃ કપોતિમ પંજરે સ્થાપયતિ, ના અસ્થાપયત, અસ્થાપિતવાન, અગ્રે ગચ્છતિ, ના અગ્રે અગચ્છત, ગતવાન ચ. તદા વૃષ્ટિઃ આરબ્ધા, ભીતઃ વ્યાધઃ આશ્રયમ અન્વિષ્યત. અન્વિષ અહીંયા સર શું થશે? તવતુ પ્રત્યાયમાં મહાવૃક્ષસ્ય આગચ્છત આગતવાન, સહ વૃક્ષમ ઉદ્દિશ્ય ભોહો અત્ર યહ વસતિ તમ પ્રતિ શરણાગતઃ અસ્મિ, માં રક્ષતુ ઇતિ અકથયત કથિતવાન. તત્ર વૃક્ષે એકઃ કપોતઃ આસીત, કપોતઃ વ્યાધસ્ય પંજરે સ્થિતાં પત્નીમ અપશ્યત દૃષ્ટવાન, તદા સા કપોતી પતિમ ઉદ્દિશ્ય ઉદિતવાન, ના તદા સા કપોતી પતિમ ઉદ્દિશ્ય ઉદિતવતી અવદત. એષઃ વ્યાધઃ શીતાર્તઃ ક્ષુધાર્તઃ અસ્માકં ગૃહં આગતઃ અસ્મિ અસ્તિ, એતસ્ય સત્કારં કરોતુ ઇતિ. નીચે વારો બોલી જાઉં સર? આખું એને સાથે છે. હા હા, એટલે તો પત્ન્યાહ વચનમ કપોતઃ અંગીકરોત, અંગીકરોત, અંગીકરો, ના અહીંયા સર શું થશે? અંગીકૃતવાન, અંગીકૃતવાન. સહ અંગા સહ અંગારકમ આનયત આનીતવાન, અગ્નિમ અજ્વાલયત અજ્વાલિતવ જ્વાલિતવાન. સર શું થશે આમાં? હા, વ્યાધમ અવદત, વ્યાધમ ઉદિતવાન, ભોહો વ્યાધ શીત બાદામ દૂરી કરોતુ ઇતિ.
अनन्तरं कपोतः चिन्तयति व्याधः क्षुधार्तः तस्मै दातुं गृहे आहारः नास्ति किं करोमि इति। कपोतः व्याधम् अवदत् उदितवान् अतिथि महाशय आहारं ददामि कृपया स्वीकरोतु इति। ततः कपोतः व्याधस्य आहारार्थम् अग्निम् प्रविष्टवान्। कपोतस्य त्यागं दृष्ट्वा व्याधः लज्जाम् अनुभवति कपोतिं बन्धनात् मोचयति। कपोति अपि पतिविरह दुःखेन अग्निं प्रविशति। इत्थं कपोति कपोतयोः त्यागं दृष्ट्वा व्याधः दुःखेन अश्रुणि स्रावयति श्रावयति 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 हा श्रावयति। नपुंसकलिंग नपुंसकलिंग नपुंसके तव तु प्रत्यन्तस्य प्रयोगाः ध्यानेन पठन्तु ध्यान से पढ़िए। फलम अपतत फलम पतितवत वाननी जगियाए वत त्रिचत्वारिंशत् अधिकम् एकशतम् अभ्यासः। उदाहरणानुसारं वाक्यानि वदन्तु उदाहरण के अनुसार वाक्य बोलिए। उदाहरणं फलम् अपतत् फलम् पतितवत् पुष्पम् अपतत् पुष्पम् पतितवत् पायल। हाँ सर। फलम अपतत फलम पतितवत पुष्पम अपतत पुष्पम पतितवत पर्णम अपतत पर्णम पतितवत विमानम अपतत विमानम पतितवत कंकणम अपतत कंकणम पतितवत आभरणम अपतत आभरणम पतितवत यानम अगच्छत यानम गतितवत आव सर। हाँ। कारयानम अगच्छत कारयानम गतित्वत मित्रम अगच्छत मित्रम गतित्वत नेत्रम अस्फुरत नेत्रम स्फुरित्वत जलम अगच्छत जलम गतित्वत पत्रम अगच्छत पत्रम गतित्वत वस्त्रम अनश्यत वस्त्रम सर आमा शू थे नष्टित ना हूँ गतवत तो नहीं क्यों लिए। हाँ 43 तवत पति तवत पति तवत गतवत गतवत हाँ गतवत गतवत स्फूरितवत नहीं नष्टवत नष्टवत। और भी सुन करूँ सर इल्ला फरी थी पुनः एक फरी थी हाँ। फलम अपतत फलम पतितवत पुष्पम अपतत पुष्पम पतितवत पर्णम अपतत पर्णम पतितवत विमानम अपतत विमानम पतितवत कंकणम अपतत कंकणम पतितवत आभरणम अपतत आभरणम पतितवत यानम अगच्छत यानम गतवत कारयानम अगच्छत कारयानम गतवत मित्रम अगच्छत मित्रम गतवत नेत्रम अस्फुरत नेत्रम स्फुरितवत जलम अगच्छत जलम गतवत पत्रम अगच्छत पत्रम गतवत वस्त्र वस्त्रम अनश्यत वस्त्रम नष्टवत कार्यम अनश्यत कार्यम नष्टवत। हाँ सर। फलम अपतत फलम पतितवत पुष्पम अपतत पुष्पम पतितवत पर्णम अपतत पर्णम पतितवत विमानम अपतत विमानम पतितवत कंकणम अपतत कंकणम पतितवत आभरणम अपतत आभरणम पतितवत यानम अगच्छत यानम गतवत कारयानम अगच्छत कारयानम गतवत मित्रम अगच्छत मित्रम गतवत नेत्रम अस्फुरत नेत्रम स्फुरितवत
स्फुरितवत् जलम अगच्छत् जलम गतवत् पत्रम अगच्छत् पत्रम गतवत् वस्त्रम अनश्यत् वस्त्रम नष्टवत् कार्यम अनश्यत् कार्यम नष्टवत्। पलक फलम अपतत् फलम पतितवत् पुष्पम अपतत् पुष्पम पतितवत् पर्णम अपतत् पर्णम पतितवत् विमानम अपतत् विमानम पतितवत् कंकणम अपतत् कंकणम पतितवत् आभरणम अपतत् आभरणम पतितवत् यानम अगच्छत् यानम गतवत् कारयानम अगच्छत् कारयानम गतवत् मित्रम अगच्छत् मित्रम गतवत् नेत्रम अस्फुरत् नेत्रम स्फुरितवत् जलम अगच्छत् जलम गतवत् पत्रम अगच्छत् पत्रम गतवत् वस्त्रम अनश्यत् वस्त्रम नष्टवत् कार्यम अनश्यत् कार्यम नष्टवत्। फलम अपतत् फलम पतितवत् पुष्पम अपतत् पुष्पम पतितवत् पर्णम अपतत् पर्णम पतितवत् विमानम अपतत् विमानम पतितवत् कंकणम अपतत् कंकणम पतितवत् आभरणम अपतत् आभरणम पतितवत् यानम अगच्छत् यानम गतवत् कार्यानम अगच्छत् कार्यानम गतवत् मित्रम अगच्छत् मित्रम गतवत् नेत्रम अस्फुरत नेत्रम स्फुरितवत् जलम अगच्छत् जलम गतवत् पत्रम अगच्छत् पत्रम गतवत् वस्त्रम अनश्यत् वस्त्रम नष्टवत् कार्यम अनश्यत् कार्यम नष्टवत्। पलक आई बाकी थैंक यू सर। आई हाँ जी गीसा जी जी गुरुजी तुम्हारा आवाज केम धीमो थई गयो। फलम अपतत् फलम पतित पतितवत् पुष्पम अपतत् पुष्पम पतितवत् पर्णम अपतत् पर्णम पतितवत् विमानम अपतत् विमानम पतितवत् कंकणम अपतत् कंकणम पतितवत् आभरणम अपतत् आभरणम पतितवत् यानम अगच्छत् यानम गतवत् कारयानम अगच्छत् कारयानम गतवत् मित्रम अगच्छत् मित्रम गतवत् नेत्रम अस्फुरत् नेत्रम स्फुरितवत् जलम अगच्छत् जलम गतवत् पत्रम अगच्छत् पत्रम गतवत् वस्त्रम अनच्छन् अनश्यत् वस्त्रम नष्टवत् कार्यम अनच्छत् कार्यम नष्टवत्। तर्हि अत्रैव विरामः। अनन्तरं श्वः वर्तमाने लट् भूते लङ् भूते तवतु। श्वः मेलिष्यामः। शुभरात्रिः। शुभरात्रिः। शुभरात्रिः गुरुजी। शुभरात्रिः।